अथ गजेन्द्रमोक्षा श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जगामपरमं जाप्यं प्राग्जन्मन्यनुशिक्षितम् गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत एतच्चिदात्मकम् पुरुषायादिबीजाय परेशाय विधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम् यस्वात्मनीदं निजमाययार्पितम् क्वचिद्विभातं क्वच तत्तिरोहितम् अविद्यदृक्साक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृत्स्नषु लोकेषु कालेषु च सर्वहेतुषु तमस्तदासीद्ग्रहणं गभीरम् यस्तस्य पारे विविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्गन्तुः पुनः कोरति गन्तुमीरितुम् यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतो दिदृक्षवो यस्य पदं सुमङ्गलम् विमुक्तसङ्गामुनयः सुसाधवः चरन्त्यलोकव्रतमम्रणं वने भूतात्मभूतासुरसमे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय स्वमायया तान्यनुकालमृक्षति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो धियां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानगणाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताश्चाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमान्नाय महार्णवाय नमोपवर्गाय परायणाय गुणार्णिच्छन्नचिदुष्मपाय तक्षोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागमः स्वयं प्रकाशाय नमस्करोमि मार्गप्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय नमो लयाय स्वांशेन सर्वतनुभिन्मनसि प्रतीत प्रत्यग्रसे भगवते बृहते नमस्ते आत्मात्मदाप्तगृहवित्तजने सुशक्तिर्दुष्पापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिस्वहृदये परिभाविताय
ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टागतिमाप्नुवन्ति किं वा शिशोराद्यपि देहमव्ययम् करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थम् वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतम् तच्चरितम् सुमङ्गलम् गायन्त आनन्दसमुद्रमग्नाः तमक्षरम् ब्रह्म परम् परेश मव्यक्तमाध्यात्मिकयो